पञ्चायुधस्तोत्रम्। स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णो चक्रं सदाहं शरणं प्रपद्ये। विष्णोर्मुखोत्थानिलपूरितस्य यस्य ध्वनिर्धानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये। रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरच्छोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये। यज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्या शनिबाणवर्षी शाङ्गं सदाहं शरणं प्रपद्ये। इमं हरे पञ्चमहायुधानां स्तवं पठेद्योऽनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति। वने रणे शत्रुजलाग्निमध्ये यदृच्छयापत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः इति पञ्चायुधस्तोत्रम्।